श्रीमहाकालमङ्गलम्। यो लोकेशादिविश्वं जनयति सकलं यश्चतुर्वर्गबीजम् सद्भक्ते चानुरूपं वितरति कृपया वेदवेद्यस्वरूपम् ज्योतिषशास्त्राधिदेवं स्थितिकरणभयुग्वासरार्कादिमूर्तिस्तम् वन्दे स्कन्दगौरी गणपतिसहितं श्रीमहाकालमीशम्। स्पष्टारोऽपि प्रजाना प्रबल भवभयाद्यं नमस्यन्ति देवा यो यव्यक्तो प्रविष्ट प्रविहित मनसा ध्यानयुक्तात्मनाञ्च बिभ्राण सोमलेखा महिवलययुतं व्यक्तलिङ्गं कपालम् लोकानामधिदेवः स जयतु भगवान् श्रीमहाकलनामा। क्रीडाकुण्डलितोरगेश्वर तनूकारादिरूढं भरानुस्वारं कल्यन्नकार रुचिराकार कृपार्द्र प्रभु विष्णोर्विश्वतनोरवन्ति नगरी हृत्पुण्डरीके वसन्नोङ्काराक्षरमूर्तिरस्य तु सदा कालोऽन्तकालो सताम्। भर्तुष्कण्ठच्च विरति गणे सादरं वीक्ष्यमाण पुण्ययायास्त्रिभुवन गुरोर्धाम चण्डीश्वरस्य धृतोद्यानं कुवलयरजो गन्धिभिर्गन्धन्धवत्यास्तोय क्रीडानिरत युवति स्नानसिक्तैर्मरुद्भिः अप्यस्मिन् जलधर महाकालमासाद्य कले स्थातव्यं तेन यन विषयं यावदत्येति भानु कुर्वन् सन्ध्या बलिपटहतां शूलिनः श्लाघनीया मन्त्राणां फलमविकलं लप्स्यसे गर्जितानाम्। इति श्रीमहाकालमङ्गलम् स्तोत्रम्